ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। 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 ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि
तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्।
ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि
तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्।
ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि
तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्।
ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ अत्रिसुताय विद्महे अनसूयापुत्राय धीमहि तन्नो दत्तः प्रचोदयात्।